जगन्नाथ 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 महाप्रभु बोला जगन्नाथ स्वामी को, बोला श्री बलदेव स्वामी को, मैया की, बोला सुदर्शन भगवान की, बोला पवित्र बाहुडा रथ यात्रा की, बोला विश्व मंगलात्मक हरि हरि बोलो। प्रेमानंदे। बोला भक्तवृंद भगवान की जय। तदेव लग्नं श्रीमेतुमेवं ताराबलं चन्द्रबलं तदेवं विद्याबलं दैवबलं तदेवं लक्ष्मीं स्वामिं तथा चक्रं समेन्द्रवस्त्रं श्रीदारुकरं उच्चस्वरपुष्पं नमामि विष्णुं श्रीदारुकरं नमां ब्रह्मण्यदेवाय गोब्राह्मणाय नमस्काय कृष्णाय गोविन्दाय नमो नमः। मध्ये देवी पराब्रह्म भगवती प्रकृतिमुनि ललिता गुप्तदेहात्मकमुनि स्वरूपाभिषितां देवी मानन्दसन्तापं सर्वजगं योगो मायासरामे कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दं भवं भानि सविते नमामि। त्वमेव त्वमेव बन्धु जगदात्ममेवं त्वमेव विद्याः त्वमेव त्वमेव सर्वं मम देव देवं कायेन वाचा मनसा देवा विषात्मेवं त्वमेव स्वभावं करोमि जगन्नाथाय भुजगेन्द्रस्वामी।